श्रीगुरुभ्यो नमः श्रीगुरुभ्यो नमः श्रीगुरुभ्यो नमः श्रीनारायणीयं दशकं 49 सर्वैः बृन्दावनप्रवेशः उपेन्द्रवज्रवृद्धं मोक्षाप्तिराहं भवत्प्रभावा विदुराहि गोपाः तरुप्रभाधातिकम् अत्र गोष्ठे अहेतुमुत्पादकनं विशङ्क्य प्रभादुयन्यत् प्रयादुमन्यत्र मनोभिधेनुः तत्रोभनन्दावितको भवर्यः जगौ भवत्प्रेरणयैव नूनम् इदप्रतीक्ष्यां विभिन्नं मनोज्ञं बृन्दावनं नाम विराजतीधि बृहद्वनं तत्खलु नन्दमुख्या विधायकोष्ठीनमथ क्षणेन त्वधन्वितत्वज्जननी निविष्ट करिष्ठयानानुकधा विशेलुः अनो मनोज्ञत्वनितेऽनुबाले कुरप्रनाथान्तरथो वधूभिः भवद्विनोदालपिदाक्षराणि प्रभीयनाज्ञायत मार्गदैर्घ्यं निरीक्ष्य बृन्दावनमीचनन्दत् प्रसूनगुन्धप्रमुखतृमौखम् अमोदता सात्वलशान्त्रलक्ष्म्या हरिन्मणिकुट्टिमभुष्टशोभां नवाहनिर्व्यूढनिवासभेदेषु अशेषकोभेषु सुभाषिदेषु नवाहनिर्व्यूढनिवासभेदेषु अशेषकोभेषु सुभाषिदेषु मनश्रियं किशोरबाली विमिश्रितपर्यहलोकदास्त्वम् अरालमार्गागतनिर्मलाभां मरालकुजाकृतनिर्मलाभां निरन्दरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाचतलोभनीयं मयूखमाला चबलं मणीनां विरिञ्चलोकस्फुरदम् उच्चशृङ्गैः गिरिं च गोवर्धनमैक्षदास्त्वं समं तथो कोपकुमारकैस्त्वं समन्धतो यत्र वनान्तमाकाः ततस्ततस्तां कुटिलामभक्ष्यः कलिन्दजां राघवदीमिवैखां तदा विदेस्मिन् विभिन्ने वचव्ये समुत्सुको वत्सघनप्रसारे सरन्सरामोदकुमारगैस्त्वं समीरकेकादिबबाहिरोहान्त नारायणाय गुरो भगवन्नमस्ते नारायणाय गुरो भगवन्नमस्ते नारायणाय गुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।